नमस्कार साथियों, स्वागत करता हूं मैं आप सबों का सरल संस्कृत संभाषण इस यूट्यूब चैनल पे। जी हाँ मित्रों, यदि आप पहली बार इस चैनल से जुड़े हुए तो सब्सक्राइब करेंगे, बेल आइकॉन बटन ऑन करेंगे मित्रों। और आइए हम सब आज का ताजा समाचार संस्कृत में सुनते हैं। मोदी काशी क्षेत्रे नाम पत्रम अदात् वाराणसी। प्रधानी श्री नरेंद्र मोदी चतुर्दश दिनांके मंगलवासरे वाराणसी लोकसभा क्षेत्रे नामपत्रं प्रदात्। मोदिना सह मुख्यमंत्री योगी आदित्यनाथ उपस्थितः पूर्वदशाश्वमेध घाट काल भैरवेश्वर देवालये प्रार्थनां समार्पयत्। अनुदानं विमुक्तम् इस्लामाबाद मूल्यवर्धनेन मूल सौकर्याभावेन च संत्रस्ताः पाकिस्तानाक्रांत काश्मीर प्रदेशस्य जनाः सर्वकारस्य विरोधे प्रतिभटनारताः सन्ति। अधुना सर्वकारः प्रतिभटनाम् अवलोक्य ईषत् आकुलितः अस्ति। अतएव पाकिस्तानाक्रांत काश्मीर प्रदेशस्य जनानाम् अभीष्टप्रापणाय 300 कोटि रूप्यकाणाम् अनुदानस्य घोषणां पाकिस्तान देशस्य सर्वकारः अघोषयत्। प्रधाने शहबाज शरीफः अनुदानम् अघोषयत्, परं संत्रस्ताः सम्प्रत्यपि प्रतिभटनायामेव अनुवर्तन्ते। केषुचित् प्रदेशेषु कलहः अपि समभवत्। भद्रतादलीयाः प्रतिभटनाकारान् नियन्त्रयितुं प्रायतन्त। भानुवासरे संपन्ने संघर्षे एकः आरक्षकाधिकारी अम्रियत। विषयम् अभिलक्ष्य स्वाभिप्रायं प्रकटयन् प्रधानी परिस्थितिम् अवलोक्य अहम् आतंकितः अस्मि, परं यदि यः कोऽपि न्यायं स्वहस्ते स्वीकरोति तर्हि सः दण्ड्यते नैव त्यक्ष्यते इति अभाणि प्रोतारा अग्रे सरामः। युवनेता चर्चार्थम् आयाति। नवदेहली लोकसभा निर्वाचनस्य अस्मिन् समये प्रधानिना नरेंद्र मोदिना सह बहिरंगतया चर्चार्थं सिद्धः अस्मि इति कांग्रेस पक्षस्य नेता राहुल गांधी पन्थावाहनम् अयच्छत्। तच्च पन्थावाहनं भारतीय जनता पक्षेण स्वयकारी। एतद्विषये वदन् भारतीय जनता पक्षस्य युवसंघटनायाः अध्यक्षः बेंगलुरु नगर लोकसभा क्षेत्रस्य साम्प्रतिकः सांसदः तेजस्वी सूर्या चर्चार्थं पक्षः सिद्धः, परन्तु मोदी नायाति चर्चायै। तस्य स्थाने युवसंघटनायाः राष्ट्रीय उपाध्यक्षः अभिनव प्रकाशः चर्चायां भागं वक्ष्यति इति अवदत्। स्ववाचमनुवर्तयन् तेजस्वी सूर्यः अभिनव वर्यः उत्तमः नायकः, तेन सम्यक् अधीतमस्ति। सः रायबरेली क्षेत्रस्य बहुसंख्यात परिशिष्ट जातीय समुदायस्य वर्तते। अतः संवादः अयं राजकीय वंश संतानस्य श्री सामान्यस्य च मध्ये भविष्यति इति सूचयति। विषयममुम् उद्देश्य सः राहुल गांधी प्रति पत्रम् एकम् अलेखित। राहुलेन सह संवादाय स्वनाम सूचितवते तेजस्वी सूर्याय अभिनवः धन्यवाद वचांसिः अकथयत्। प्रजाप्रभुत्व संविधानयोः विचारे चर्चा भवेत् इत्यपि सः अभिप्रैत्। श्रीराम नाम जपाभियानं रजतपीठपुरम् उडुपी नगरस्य पश्चिम वीथिकायां कन्नड़ भाषायां विद्यमाने श्री लक्ष्मी वेंकटेश देवालये गौड़ सारस्वत ब्राह्मण समाजस्य श्री गोकर्ण प्रतिगाली जीवोत्तम मठस्य 50-500तम वर्षाचरणं श्रीमठस्य अधिपतेः श्री विद्याधीश श्री चरणैः उपदिष्टं श्रीराम नाम जपाभियानम् अक्षय तृतीयायां समारभत। श्री आलये देवसन्निधौ सामूहिकी प्रार्थना श्री सीतारामस्य भावचित्रस्य शोभायात्रया श्री सच्चिदानंद सभागृहे श्री राम नाम जपः प्रारब्धः। एतत् राम नाम जपस्य अभियानं 25-20सहस्रतम वर्षस्य अक्टोबर 18 दिनाङ्कपर्यन्तं प्रचलिष्यति। श्रोतारः अग्रे सरामः। श्रोतारः अग्रे सरामः। पक्षं प्राविशत् चंडीगढ़।
पंजाब राज्यस्य भारतीय जनता पक्षस्य नायकः स्वर्ण सलारियः आम आदमी पक्षं प्राविशत्। सः गुरुदासपुर लोकसभा क्षेत्रात् स्पर्धाकाङ्क्षी अवर्तत। परं भारतीय जनता पक्षस्य मुख्याः तस्मै स्पर्धानुमतिपत्रं निराकुर्वन् अतः संतृप्तः सलारियः आम आदमी पक्षं प्रविष्टः। पंजाब राज्यस्य मुख्यमंत्री भगवंत मानः तं पक्षं प्रति स्वागतीकृतवान्। गुरुदासपुर क्षेत्रात् भूतपूर्वः शासकः दिनेश बाबू स्पर्धमानो वर्तते। स्पर्धानुमतिपत्र निराकरणात् आरभ्य सलारियः क्रुद्धो भूत्वा पक्षस्य वरिष्ठानाम् उपरि आक्षिपन् अवर्तत। इतः प्राक् गुरुदासपुर क्षेत्रस्य उपनिर्वाचने कृतस्पर्धाः सलारियः कांग्रेस पक्षस्य सुनील जाखड़स्य पुरतः पराजितः आसीत्। तदनु सुनील जाखड़ एव भारतीय जनता पक्षं प्रविश्य राज्य घटकस्य अध्यक्षो अभवत्। मंडी चित्रनटी कंगना रनौत भारतीय जनता पक्षस्य अभ्यर्थिनी भूत्वा मंडी क्षेत्रात् लोकसभा निर्वाचनाय नामपत्रं प्रादात् इति मुख्य वार्ता। श्रोतार अग्रे सरामः। जयशंकर उवाच मुंबई नगरे पत्रिका गोष्ठ्यां सम्भाषमाणः भारत विदेशांग सचिव जयशंकर भाषत विदेशैः सह कृतानि परमाणुसन्धानानि निरीक्षानुगुणं न पूर्णानि इति पृष्टाय प्रश्नाय जयशंकर परमाणु हानिं प्रति द्वितीय पुटे पठामः। नागरिक दायित्व नियमं दशोत्तर 2000 रीत्यां विदेशी वितरकानां संकटं कथं परिहर्तव्यमिति द्रष्टुं तैषाधिक संभाषणस्य आवश्यकता वर्तते इति अवदत्। एवं संवादः कैश्चन देशैः सह न अन्वेति अतः आहत्य प्रक्रियायां विलम्बो जातः इति अकथयत्। गते डिसेम्बर मासे रष्या प्रवासे जयशंकरः उडंकुलं परमाणुस्थावरस्य भविष्यत्कालीनानां विद्युत् घटकानां निर्माण विषये रष्या भारतदेशो प्रमुख संधानाय हस्ताङ्कनम् अकुरुताम्। उडंकुल प्रदेशे 1000 मेगावाट सामर्थ्ययुतानि 4 परमाणुस्थावराणि निर्मितानि। तावती एव सामर्थ्ययुते रियाक्टर द्वयं निर्मीयमाणमस्ति। एतत् बृहत् परमाणुद्यानं वर्तते। श्रोतारः अग्रे सरामः। 29तमवारं माउंट एवरेस्ट आरोहणं नवदली नेपालस्य पर्वतारोहणकर्त्री कमिरीटा शेर्पा 29तमवारं माउंट एवरेस्ट शिखरम् आरुह्य इतिहासम् अनिर्मात्। एषा गतसप्ताहे जगतो अत्यन्तम् उन्नतशिखरयुतं माउंट एवरेस्ट गिरिं गतसप्ताहे एव 2 वारम् आरोहत्। इदानीं पुनश्च एवरेस्ट शिखरं प्राप्य इति अधिकवारं शिखरारोहणं कृतवती। जगतो एकैका महिला इति स्वनाम्ना पञ्जीकरणं स्वयमेव भञ्जत। 28 आरोहिभिः युक्ता गणा भानुवासरे प्रातः 7.25 अर्थात् सपाद 25 सप्तवादने 7 समिट ट्रैक्स संघटिते आरोहण कार्यक्रमे एषा कमिरीटा माउंट एवरेस्ट शिखरं प्राप्नोत्। श्रोतारः अग्रे सरामः। बिहार नायकस्य निधनं नवदेहली। बिहार प्रान्तस्य पूर्वोपमुख्यमन्त्री अभावी परिषदः बिहार प्रान्तस्य पूर्वोपमुख्यमन्त्री अभावी परिषदः संयोजकः भाजपक्षस्य ज्येष्ठः नायकः सुशील कुमार मोदी निधनम् अयात्। 270 षण्मास पूर्वं कर्करोगेण बाधितः इति ज्ञातम्। अतः लोकसभा निर्वाचन प्रचारे भागं न स्व्यकरोत्। भारतीय जनता पक्षः एतं तारान्कित प्रचारकः निर्वाचन प्रणालिकायां सदस्यः इति असूचयत्। एषः स्वस्य 30 वर्षाणां राजकीय जीवने शासकः, एमएलसी लोकसभा सदस्यः, राज्यसभायाः सदस्यश्च भूत्वा कार्यं निर्वहत्। एतस्य निधनाय भाजपक्षस्य नायकाः सन्तापं व्यक्तकार्षन्। प्रिय श्रोतारः अग्रे सरामः। आर्थिक साहाय्यं दत्तं माले। माल्डीव्स देशस्य अध्यक्षः मोहम्मद
मयिजुः चीनादेशस्य परतः स्वमनोभावं प्रादर्शयत् इति धिया भारतेन सह राजतान्त्रिकसम्बन्धः शिथिलितः वर्तते। मुइजुः भारतदेशं दूरीकुर्वन्तु इति आकरणामपि दत्तवान् वर्तते, तथापि भारतदेशः आर्थिक संकष्टे पतिताय माल्डीव्स देशाय आर्थिक साहाय्यम् अदात्। सद्भावनायाः क्रमेण अनुसारेण च माल्डीव्स देशाय आय व्यय साहाय्यस्य विस्तरणं कर्तुं भारत सर्वकारः निर्णयिषि। अस्माकं विज्ञप्त्यनुसारेण भारत सर्वकारः 17,400 कोटि रूप्यकाणां साहाय्यम् अयच्छत् इति माल्डीव्स देश सर्वकारः प्राकटयत्। कोविड रूपान्तरणं संदृष्टम्। श्रोतारः ध्यानेन वयं पश्यामः। मुंबई थाना प्रदेशे कोरोनाया नूतन ओमिक्रॉन सब वेरिएंट केपी 2 इत्यस्य 20 प्रकरणानि दृष्टानि। एतन्मध्ये अमरावत्यां 7, शोलापुरे 2, छत्रपति संभाजीनगरे 7, अहमदनगर नासिक नगरयोः एकैकम् इव प्रकरणानि समदृश्यन्त इति महाराष्ट्र राज्यस्य जीनोम सीक्वेन्सिंग संयोजक डॉक्टर राजेशु असूचयत्। सोमवासरे च पुण्यपत्तने मुंबई मध्ये कोविड-19 इत्यस्य 6 नूतन प्रकरणानि पञ्जीकृतानि इति आरोग्य विभागः अवदत्। श्रोतारः अग्रे सरामः। झंझावात वृष्टिभ्यां नव मृते। मुंबई झंझावात भूरि वृष्टिभ्याम् अयसो बृहत् प्रचार फलकं पेट्रोल पंप उपरि पतित्वा 9 जनानां मरणं भूत्वा 70 जना व्रणताः इति घटना घायकोपर भागे अघटि। सोमवासरे फलकस्य अधः केचन संलग्नाः इति अधिकारी असूचयत्। प्राणे अन्विष्टः नागपुर महाराष्ट्र मध्य प्रदेश राज्ययोः सीम्नि वर्तमान व्याघ्र संरक्षितारण्ये इदम प्रथमतया अत्यन्तं विरलः चित्रकमार्जारः अक्षिपथम् आगतः अस्ति। प्रेमचाख्ये रक्षितारण्ये सः अवलोकिता योजिताः आसन्। अरण्ये सूक्ष्म भावचित्रग्राहकाः योजिताः आसन्। तेषां दृश्यावलीनाम् अवलोकनेन चित्रकमार्जारस्य अस्तित्वं ज्ञातमस्ति इति रक्षितारण्यस्य उपनिर्देशकः प्रभुनाथ शुक्लः वार्ता संस्थां प्रत्यवादीत्। सवदन् मध्य भारते इदं प्रथमतया चित्रकमार्जारः केवलं फ्रेंच रक्षितारण्ये एव अवलोकितः अस्ति। एषः चित्रक इव दृश्यमानः मार्जारः एशिया खण्डस्य पूर्वाग्नेय दक्षिण भागेषु नैसर्गिकतया जीवति, परं मध्य भारते तस्यास्ति अस्तित्वम्। इदं प्रथमतया एव अवलोकितम्। विनाशकूटौ विद्यमान प्राणी इति असौ अभिज्ञातः अस्ति। भारतस्य ईशान्य दक्षिण भागेषु सामान्यतया एषः अवलोक्यते। भारते अरण्य मार्जाराणां 15 प्रभेदाः सन्ति। श्रोतारः अग्रे सरामः। भारत हिताय पाकिस्तान प्रेम कियत् वाञ्छितं। डॉक्टर वीडी हेगड़े मैसूरु कांग्रेस पक्षस्य कथनशूरेषु मणिशंकर अय्यर अन्यतमो मुख्यः। भारतेन पाकिस्तानस्य समादरः कर्तव्यः। सोऽस्ति अण्वस्त्र समन्वितो देशः, तेन सह विरोधिता दुरन्ता भवति इति अय्यर वर्यस्य कथनं सम्प्रति विवादाय जातम्। कांग्रेस पक्षस्य पाकिस्तान प्रेम सुस्पष्टं। पाकिस्तानस्य भूतपूर्वेण केनचिन् मन्त्रिणा राहुलो भारतस्य प्रधानी भविष्यति चेत् पाकिस्तान वास्तव्याः मोमुद्यन्ते, अपि च तेषां सम्भ्रमविधिं वर्णयितुं न शक्यते इति प्रोक्तम्। अत्र प्रसंगे स्मर्यते चीन पाकिस्तान देशो भारतस्य प्रतिवासिनो मित्रं परिवर्तयितुं सुकरम्, किन्तु प्रतिवासिनं परिवर्तयितुं न शक्यते इति अटल बिहारी वाजपेयी वर्यस्य ध्वनितिः वितथैव। सम्प्रति चीन पाकिस्तान देशो भारतस्य प्रतिवासिनो शत्रुः स्तः। वरं दूरवर्ती शत्रुः प्रतिवासिनः शत्रोः। चीन भारत पाकिस्तान देशाः परस्परं भावयन्ति चेत् सुखमेदन्ति,
इति वक्तुं सुकरं, किन्तु भारत द्वेष एव त्रायते इति तयोर्लाभगणितम्। जिनेन प्रेरितः पाकिस्तान देशो भयोत्पादकान् उत्पाद्य तेभ्यः प्रशिक्षणं शस्त्राणि च दत्त्वा तान् भारतं प्रवेशयति। एतद् दुर्वृत्तं विरमति चेत् उभयहितं सिद्ध्यति। पाकिस्तानस्य राजकीय क्षेत्रात् भारतद्वेषो निर्गच्छतु इति तस्मिन् निष्क्रान्ते पाकिस्तान प्रेम सार्थकं भवति। अय्यर वर्यस्य पाकिस्तान प्रेम स्वपक्षहिताय न तु भारतहिताय। मोदी वर्यो यद् विकसितं भारतं दिदृक्षते तस्य सन्ति बहवः शत्रवः। श्री शंकराचार्य स्तोत्र साहित्यम चतुर्थम। श्री शंकराचार्याणां काले जना विविधानि मतानि अवलम्बन्ते स्म। वैष्णवं शैवं गाणपतं कौमारं शाक्तं शौरमिति षण्मतानि तदा बहुभिर्जनैः अनुश्रियन्ते स्म। सर्वे देवा एकस्य एव परब्रह्मणः रूपविशेषाः। यस्य कस्यापि देवस्य पूजा एकमेव ब्रह्म प्राप्नोति इति तत्त्वं ब्रुवाणाः शंकराचार्याः सर्वेषां देवानां स्तोत्राणि रचयामाशुः। तत्र विष्णु स्तोत्राणि बहुनि तैः विरचितानि। तेषां भुजंग वृत्तं प्रियम् आसीत्। अतः विष्णु भुजंग प्रयात स्तोत्रम् श्री राम भुजंग प्रयात स्तोत्रम् इति प्रसिद्धं स्तोत्रद्वयम्। विष्णु पादादि केशांत वर्णन स्तोत्रम् श्रगधारा वृत्ते निबद्धम्। ततो विष्णोः जनप्रियाणि रूपाणि वर्णयितुं रचितानि पाण्डुरंगाष्टकाच्युताष्टक कृष्णाष्टकानि एवं जगन्नाथाष्टकं सुलभ भाषया आर्या छंदसि रचितम्। विष्णु षट्पदी स्तोत्रम च विष्णु परम एव आचार्याणां हरिभक्ते प्रसिद्धा। सदा श्रीमन्नारायणं ते स्मरन्ति। अतः तदीयेषु विष्णुस्तोत्रेषु भक्तिः प्रवहति। मोहमुद्राख्ये स्तोत्रे मोहमुद्गाराख्ये स्तोत्रे समस्तस्य प्रपञ्चव्यापरस्य व्यर्थतां निरूप्य विष्णुभाजनमेव शरणमिति ते उपदिशन्ति। अतः एतानि स्तोत्राणि सर्वैः आस्तिकैः सततं पठनीयानि, पूजा काले अनुसन्धेयानि च। इतर देवता स्तोत्र विषये पुनः वक्ष्यामः अग्रे सरामः। मे प्रिय श्रोतारः, अद्यतनीयाः वार्ताः अत्रैव समाप्यन्ते। मिलामः पुनः अभिनववार्ताभिः सह। श्वः तावत् मंगलम भवतु। जयतु संस्कृतम, जयतु भारतम। साथियों, आज की वार्ता यहीं पे समाप्त करता हूँ। आज के लिए इतना ही। नमः संस्कृताय। पहली बार आप इस चैनल को देख रहे होंगे तो सब्सक्राइब करेंगे, बेल आइकॉन बटन ऑन करेंगे। मित्रों, उन तमाम संस्कृत प्रेमियों तक आप पहुंचाने का कष्ट करेंगे जिनसे समाज को, राष्ट्र को लाभ मिल सके। आज के लिए इतना ही। नमो नमः।